भारत वर्ष रे संस्कृत भाषा को गुरुत्व देवा पाई समस्त सब लेवल रे प्रचेष्टा करबा पड़िबो। संस्कृत एक एमती गोटे भाषा मतलब अति सुंदर भाषा तापर तार महत्व रही आमर जिते महाभारत कहतु कि आपणकर रामायण कहतु सब संस्कृत भाषा भी उद्धृत होती। आम समस्ते ये भाषा को गुरुत्व देकी तार बहुल प्रसार पाई बोलिकी आम समस्ते चेष्टा करने पड़ो आम समस्त लेवल रे। तो से आमर सिस्टम जो आगू जाइए आम समस्ते से आगू जावा एति कही मु मोर वाणी विराम दूसरी। भारत माता की जय। धन्यवाद महोदय। अत्र अस्माकम् उपस्थितः अस्ति अस्माकं प्रान्तस्य प्रान्तसङ्घटन मन्त्री माननीय जयानंद स्वामी महोदयः। महोदयस्य अपि अत्र स्वागतम् अस्ति। धन्यवाद महोदय। सम्प्रति अस्माकं कार्यक्रमे उपस्थिताः सन्ति मुख्य वक्तारः मान्यः प्रोफेसर सुकान्त कुमार सेनापति वर्यः। महोदयं निवेदयामि अस्माकं कृते कुर्वन्तु इति। मान्यः सुकान्त कुमार सेनापति महोदय। वंदे संस्कृत मातरम। यत्कृपा लवमात्रेण मुक्तो भवति पंडितः वेदशास्त्र शरीरां तां वाणीं वीणाकरां भजे। परम आदरणीय अद्यतन अस्य उपवेशनस्य व्याख्यानमाला कार्यक्रमस्य मुख्य अतिथिरूपेण समवेताः अस्माकं उत्कल गौरवभूताः माननीय विधायक महोदय मनोरंजन महोदयाः, उत्कलस्य संस्कृत भारती संगठनस्य सर्वेपि विविध पदाधिकारिणः कार्यकर्तारः प्रत्यक्षेण परोक्षेण ये अत्र आभासीय पटले सन्ति ये च न सन्ति सर्वेषां कृते अहं हार्दम् अभिनंदनम् अभिवंदनं करोमि। मम ध्वनिः श्रूयते? आं महोदय, स्पष्ट अस्ति। आं महोदय। अस्तु। वयं नितरां गौरवम् अनुभवामः यतः अस्माकं जन्म भारते अभवत्। भारतमस्ति ऋषिराष्ट्रम्। अस्माकं ज्ञानधनैः तपोधनैः मनीषिभिः सकल लोककल्याण कामनया यत् तत्त्वम् उपायनीकृतं तदेव तत्त्वम् अस्माकं जीवनस्य समाजस्य राष्ट्रस्य च पाथेयभूतम् अस्ति। तस्यैव तत्त्वस्य व्याख्यानं विद्या शिक्षा इत्यादिभिः शब्दैः व्यवहारः क्रियते। एतस्मिन् क्रमे भारतीय विद्या इति कथनेन सामान्यतः अस्माकं ऋषिविद्यानां परिगणना भवति। ऋषिभिः प्रणीतानां विद्यानाम् एव ग्रहणं भवति। तदस्ति संस्कृतं। सा या विद्या संस्कृतनिष्ठा वर्तते, संस्कृतभाषया वर्तते। तस्या विद्यायाः मूलं संस्कृतम् अस्ति। मित्राणि, संस्कृतम् अस्माकं हृदयं वर्तते। भारतीयानां विवेकस्य च वाणी वर्तते। यदा हृदयं संस्कृतं विवेकस्य च वाणी संस्कृतं तं विहाय वयं स्वजीवनम् अग्रे नेतुं जीवनयात्रां वा कर्तुं न शक्नुमः इति निश्चप्रचम्। अत एव भारते उत्पन्नाः सर्वोऽपि मानवः संस्कृत रक्तेन प्रवाहितः तस्य नाड्यादयः भवन्ति इति अङ्गीकरणीयमेव भवति। तर्हि तदिदं संस्कृतं या भारतीयविद्यायाः मूलभूतं वर्तते। तस्मिन् संस्कृते ज्ञानविज्ञानम् आयुर्वेदचिकित्साशास्त्रं योग वेदान्तादि दर्शनशास्त्रं
विविधशास्त्राणि विविधविज्ञानयुक्तानि तत्त्वानि निरूपितानि सन्ति अस्माकं महर्षिभिः। तस्मिन् सन्दर्भे यदा तत् एकैकमपि तत्त्वम् अथवा एकैकमपि शास्त्रम् एकैकापि विद्या अस्माकं सर्वेषाम् उपकारिणी वर्तते। एतस्मिन् क्रमे अस्माकं यत् योगदर्शनं वर्तते, यत् महर्षि पतञ्जलिना विरचितं लोकाय प्रदत्तं, तत् केवलं दर्शनरूपेण शास्त्ररूपेण नास्ति। शास्त्रं तु अस्ति, परन्तु केवलं शास्त्रस्वरूपम् एव तस्य इति न। वस्तुतः योगशास्त्रं योगदर्शनम् एकं सम्पूर्णं विज्ञानम् आधुनिककाले अद्यतनसमाजस्य अधिकतया डिमाण्ड् जनानां तत्र अपेक्षा योगदर्शनस्यैव वर्तते, योगस्यैव वर्तते। कुतः तत्र न केवलं सैद्धान्तिकस्वरूपाणां निरूपणं कृतं, किन्तु प्रयोगधर्मस्यापि निरूपणं सम्यक् कृतं वर्तते। स प्रयोगधर्मपक्षः एव विज्ञानपक्षः वर्तते। अतः योगः भवति आध्यात्मिकम् अनुशासनं। कोऽयं योगः इत्युक्ते आध्यात्मिकम् अनुशासनं। शरीरमनसोः समञ्जसनं येन जायते तद्भवति योगः। संयोगयोगः अतएव उक्तं वर्तते, संयोगयोग इत्युक्तः जीवात्मा परमात्मनोः इति योगस्य परिभाषा शास्त्रे उक्ता वर्तते। जीवा भिन्नः परमात्मा भिन्नः, उभयोः अभेदसम्पादनं करोति यत् तत्त्वं तदेव भवति योगतत्त्वम् इति दर्शनदृष्ट्या तस्य परिभाषा। योगश्चित्तवृत्तिनिरोध, योगसमाधिः इत्यादिभिः वचनैः योगस्य स्वरूपं निरूपितं वर्तते अस्माकं मनीषिभिः। चित्तवृत्तीनां योगतत्त्वमिदम् अस्माकं लोकयात्रातः परलोकयात्रापर्यन्तम् उपकरोति। धर्मादि पुरुषार्थतः परमपुरुषार्थं मोक्षं प्रति नयति। अतः पुरुषार्थसाधकम् इदं तत्त्वं वर्तते। पुनः ब्रह्माण्डे संसारे यद्वयं यस्याः सत्तां वयम् अनुभवामः, सा सत्ता यद्यपि स्थूलरूपेण दृश्यते, परन्तु तस्य सूक्ष्मस्वरूपं यत् वर्तते, परमाणुरूपं यत् वर्तते, तदेव वर्तते योगतत्त्वं सूक्ष्मस्वरूपं। स्थूलरूपेण तस्य अभ्यासादिकं वयं पश्यामः। अतः योगस्य आधुनिकसमाजे एकं सम्पूर्णं मानवविज्ञानं मानवजीवनस्य पूर्णता निर्माणाय उपयोगीकृतं विज्ञानं वर्तते योगदर्शनम्। अत एव मया विषयः योगविज्ञानमिति दत्तं। तत्र विज्ञानम् इत्युक्ते केवलं सैन्स् इति रूढं न। विज्ञानं नाम ज्ञानयुक्तं सकलकल्याणगुणविकासपरकं यद्धि तत्त्वम् अस्माकं जीवनं प्रभावयति, तदेव वर्तते योगपदस्य अर्थः। स एव अर्थः वर्तते। योगः मानवजीवने कथम् उपकरोति इत्युक्ते, अशान्तं मनः शान्तं करोति, अस्वस्थं शरीरं स्वस्थं करोति, निष्क्रियं जनं सक्रियं करोति, स्थूलं शरीरं प्रभावयति, भावनाम् अपि प्रभावयति, चैतन्यम् अपि प्रभावयति, मनः अपि प्रभावयति। यतो तत्त्वमेकं, प्रयोजनानि कार्याणि अनेकानि सन्ति, लाभाः अनेके सन्ति। अतः आरोग्यरक्षणं तथा स्वस्थजीवनार्थं यद्धि विज्ञानम् उपकरोति तदेव विज्ञानं वर्तते योगविज्ञानम्। यतो हि स्वस्थः यदि मनः, स्वस्थं यदि शरीरं, तेन स्वस्थं मनः शरीरेण अस्माभिः धर्माचरणं कर्तुं शक्यते। अतः महाकवि कालिदास इति कथयति,
शरीरमाद्यं खलु धर्मसाधनं। तर्हि शरीरस्य स्वस्थता सम्पादनार्थं न केवलम् आधुनिकचिकित्साविज्ञानम् उपकरोति, अपि तु योगविज्ञानम् अत्यन्तम् उपकारकं नित्यसमस्यापरिहारकं वर्तते। आधुनिकचिकित्साविज्ञानं तत्कालं पीडां कदाचित् अपनुदति, निवारयति, परन्तु योगविज्ञानं भवतु आयुर्विज्ञानं भवतु यद् अस्माकं ऋषिभिः प्रदत्तं वर्तते उपहाररूपेण अस्माकं कृते, तत्तु चिरन्तनं सुखं दापयति। अतः आरोग्य स्वस्थजीवनाय स्वस्थमनसः कृते तत्र योगः उपयोगी वर्तते। स च योगः कर्मयोगः, ज्ञानयोगः, भक्तियोगः, क्रियायोगः इति सामान्यतया यदि चिन्तयामः तर्हि कर्मयोगस्य कुत्र प्रभावः? कर्मयोगेन शरीरस्य प्रभावः। कर्मयोगः शरीरं प्रभावयति, ज्ञानयोगः मनः प्रभावयति, भक्तियोगः भावनां प्रभावयति, क्रियायोगः बलं वर्धयति, नाम तत्र शक्ति सामर्थ्यं संवर्धयति, इम्युनिटी इति वदामः आङ्ग्लभाषायाम्, इम्युनिटी पवर्। यदा कोरोना समये सर्वे तेन अपरिचितरोगेण पीडिताः आकस्मिकरूपेण, तदा अस्माकं जीवनस्य रक्षणं योगद्वारा एव जातमस्ति बहुधा। तदनन्तरं तत्र औषधादिकम् आगतं सर्वं, परन्तु आरम्भे तु औषधं न आसीत्। अतः औषधसेवन अनन्तरं वस्तुतः बहवः मृताः, परन्तु ततः पूर्वं यावत्पर्यन्तम् औषधं बहिर्नागतं तावत्पर्यन्तमपि मृत्युसंख्या न्यूना एव आसीत्। तस्य रक्षणं केन कथं जातं? जीवनस्य रक्षणं नाम योगविज्ञानेन, योगचिकित्साद्वारा, योग अनुष्ठानद्वारा। अतः एतादृशं तत्र उपकारकं यद् वर्तते तदेव वर्तते विज्ञानं। यथा विज्ञानम् अस्माकं भौतिकीं समृद्धिं संवर्धयति, लौकिकम् आनन्दं प्रददाति, तथैव योगदर्शनं, योगशास्त्रम् अथवा योगविज्ञानम् अस्माकं बाह्य स्थूल शरीरं तु संवर्धयति, रक्षति, अनन्तरम् आन्तरिक शौचमपि सम्पादयति, मनसः शुद्धतामपि सम्पादयति। अतः मनः यदा परितुष्टं भवति तदा पुनः काठिन्यं न अनुभवति जनः। अतः मनसि च परितुष्टे को धनी को दरिद्रः तदर्थम् उक्तं वर्तते अस्माकं शिष्टेः। अतः मनसः स्वस्थता, शरीरस्य च स्वस्थता, उभयस्वस्थता सम्पादने योगस्य एव प्रधानभूमिका वर्तते इति निश्चयेन वयं वक्तुं शक्नुमः। एतावत् योगशास्त्रस्य मूलं कुत्र अस्ति इति किञ्चित् अहं सूचनार्थम् अत्र वक्तुम् इच्छामि। वेद उपनिषत् साहित्य शैवागम वैष्णवागम तांत्रिक परंपरा, भारतीय दर्शन, रामायण, महाभारत, भगवद्गीता, जैन बौद्धादि परंपरातः योगदर्शनस्य विचाराणाम् उद्भवः अस्ति। योगदर्शनस्य ये विचाराः तत् मूलरूपेण एतेषु साहित्येषु उपलभ्यन्ते। अतः मूलस्रोतः, योगस्य स्रोतः अस्माकं भारतीय विद्या एव वर्तते, यस्याः विद्यायाः मुख्यं लक्ष्यं वर्तते निःश्रेयसः। यां विद्यां प्राप्तुं प्रधानम् उपायं वर्तते श्रद्धा। अतएव श्रद्धावान् लभते ज्ञानम् इति भगवता उक्तं वर्तते। अतः एतस्मिन् विषये यदि अस्माकं श्रद्धा भवति तदानीमेव अस्माकं लाभाः अनेके भवन्ति। इदं हि योगविज्ञानं न केवलं भौतिकं समृद्धिं जनयति, अपि तु आध्यात्मिकीं समृद्धिं संवर्धयति, आध्यात्मिकं बलं वर्धयति। अतः आध्यात्मिकं बलं यस्य दृढं भवति तस्य कोऽपि क्लेशः, लौकिकक्लेशः
लौकिकक्लेशेन सह प्रभावितः न भवति। तस्य श्रमकरणे, त्यागविषये, धैर्यविषये, अनुकूलचिन्तनविषये यत् सामर्थ्यं वर्तते तत् सामर्थ्यं सर्वात्मना वर्धते, विकसितं भवति। एते चत्वारः अपि अंशाः आत्मकल्याणगुणाः भवन्ति। एतेषाम् आत्मकल्याणगुणानां विकासः योगद्वारा एव भवितुमर्हति, न अन्यथा इति निश्चयेन वयं चिन्तयितुं शक्नुमः। पुनः योगदर्शनस्य अथवा योगस्य अद्यत्वे न केवलं भारते अपि तु भारतात् बहिः विश्वस्तरे अपि योगदर्शनमिदं योगतन्त्रम् अथवा योगतत्त्वं सर्वैः अकुण्ठितमनसा मुक्तमनसा स्वीकृतं वर्तते। किमुच्यते, अपना लिया है, योग को सबने अपना लिया है। किसी द्विधा विचार के बिना, संशय के बिना सर्वे स्वीकृतवन्तः, सादरं स्वीकृतवन्तः। इति किमर्थं स्वीकृतवन्तः इत्युक्ते अत्र सुखम् अस्ति। मानवजीवनस्य यत् या कामना वर्तते सा वर्तते सुखकामना। यतोहि सर्वोऽपि सः शिक्षितः भवतु अशिक्षितो वा भवतु सुखमेव कामयते। यतोहि श्रुति, भगवती श्रुति कथयति सुखं मे स्यात् दुःखं मा भूत् इति। तर्हि तादृशं सुखं तद् भौतिकं भवतु आध्यात्मिकं वा भवतु, उभयमपि सुखं केवलं योगतः एव प्राप्तुं शक्यते। अपि च योगशास्त्रस्य योगदर्शनस्य यत् सैद्धान्तिकपक्षविषये वयं श्रुतवन्तः, ज्ञातवन्तः, परन्तु प्रयोगः यावत्पर्यन्तं न क्रियते तस्य प्रयोगपक्षे एव चिकित्साविज्ञानरूपेण अस्माकं कृते उपकरोति। तर्हि विविधानि अष्टाङ्ग योगाः सन्ति, अनन्तरं विविधानि आसनानि सन्ति, व्यायामाः सन्ति। एतत् सर्वं चिकित्साविज्ञानरूपेण कार्यं करोति इति कृत्वा योगशास्त्रं विज्ञानम् एव अस्ति आधुनिककाले वर्तमानसमाजे। अपि च इदं हि योगविज्ञानं न केवलं कस्यचित् वर्गस्य कृते निश्चितं, यः कोऽपि अस्य उपयोगं कर्तुं शक्नोति। तत्र वृद्धः भवतु, बालः भवतु, शिक्षितः भवतु, निरक्षरः वा भवतु, राजनेता भवतु, कोऽपि वा भवतु, कस्मिन्नपि पदे विद्यमानः अपि कस्यामपि स्थितौ विद्यमानोऽपि योगं यदा आश्रयते, योगस्य आश्रयं स्वीकरोति, योगस्य अधीने तिष्ठति, तदानीं तस्य जीवनं सुखमयमेव भवति, न तु दुःखं। दुःखमपि तदानीं सुखायते। कदाचित् केनचित् प्रसङ्गवशात् आध्यात्मिक आधिभौतिक आधिदैविक दुःखप्रसङ्गः कदाचित् आगच्छेत्, तदापि तद्दुःखं न दुःखाकरोति मानवं, सर्वथा सुखिनं करोति। अतः एतस्य आवश्यकता अस्ति। अपि च इदं योगविज्ञानम्, अस्य प्रचारप्रसारः, अस्य प्रसिद्धिः कं पक्षं स्वीकृत्य जातः समाजे अथवा राष्ट्रे विश्वे, प्रयोगपक्षमेव स्वीकृत्य। यदि तत्र औट्पुट् सर्वोऽपि लोकः प्रयोजनम् इच्छति। मया योगकरणेन किं लभ्यते यदि कश्चित् चिन्तयति, तर्हि यानि यानि आसनानि निर्दिष्टानि सन्ति, प्रत्येकस्यापि आसनस्य कश्चन परिणामः, फलश्रुतिः वर्तते, रिजल्ट् वर्तते। तदेव औट्पुट् अस्ति, प्रयोजनम् अस्ति। तर्हि प्रयोजनं किं? विविध आसनानाम् एकैकस्य आसनस्यापि प्रयोजनम् उक्तं वर्तते अस्माकं मनीषिभिः। तद् प्रयोजनमेव विज्ञानरूपेण अस्मान् उपकरोति। चिकित्सा विज्ञानम् एव वर्तते। यः उपचारः आयुर्वेद चिकित्सा विज्ञानेन आयुर्वेदद्वारा भवति अथवा आधुनिक चिकित्सा पद्धत्या भवति, तत् कदाचित् योगे अपि सम्भवति। अतः योगस्य प्रयोगपक्षस्य एव प्राधान्यम् अस्माभिः देयं भवति।
यत् अस्माकं सर्वात्मना विकासे उपकरोति। पुनश्च प्रयोगस्य यावत्पर्यन्तं प्रचारप्रसारः न भवति, अस्य प्रचारप्रसारः बाबा रामदेव द्वारा कृतं, परन्तु अस्माकं यशस्वी प्रधानमन्त्री महोदय नरेन्द्रभाई मोदी महोदय यदा प्रधानमन्त्रीरूपेण समागतः, तत्र जातिसङ्घे यदा उद्बोधनं कृतवान् 14-2000 सेप्टेम्बर् मासे 27 दिनाङ्के, तदा सर्वैः विश्वस्थितनागरिकैः सश्रद्धं तत् स्वीकृतम्, अङ्गीकृतं। तदारभ्य 14 जून् 21 दिनाङ्कः विश्वयोगदिवसरूपेण न केवलं भारते अपि तु सम्पूर्णे विश्वे परिपाल्यते। अतः रथस्य यथा चक्रं यदि दृढं भवति तर्हि रथः स्वलक्ष्यं प्रापयति रथारूढं जनं। एवमेव यदि अस्माकं मनः शरीरम् उभयमपि स्वस्थं भवति योगद्वारा, तदानीं मानवः स्वकीयं लक्ष्यं प्राप्तुं सहजताम् अनुभवति, विरक्तः न भवति, तत्र निराशाभावः नागच्छति, आत्मविश्वासस्य वृद्धिः भवति। अतः अस्य प्रयोगपक्षस्य अनन्तरं यदा प्रचारप्रसारः बहुलतया जातः, बाबा रामदेवेन अपि कृतः, अनन्तरम् अस्माकं प्रधानमन्त्री महोदयेपि प्रोत्साहनं कृतं, तदा आरभ्य निरन्तरं प्रायः 10 वर्षाणि अभवन् वयं विश्वयोगदिवसं परिपालयामः। एतत् एकम् उत्सवम् इति न, एकं लक्ष्यमिति न, वस्तुतः एका यात्रा वर्तते, आजीवनं यात्रा वर्तते, सततप्रक्रिया काचित् वर्तते। एषा प्रक्रिया सर्वदा अस्मान् रक्षिष्यति इति नास्ति संशयः। पुनः योगदर्शनस्य सैद्धान्तिकपक्षं यदा वयं चिन्तयामः, सिद्धान्तस्तु ज्ञायते, तत्र समाधि इत्यादि विषये चर्चा कृता वर्तते। सिद्धान्तानां सम्यक् ज्ञानेन, षड्विंशतितत्त्वानां सम्यक् ज्ञानेन तत्र निःश्रेयसप्राप्तिः भवति, अपवर्गः मिलति, कैवल्यप्राप्तिः भवति इति। पुनः तस्य उपासनादि तन्त्रम्, ओङ्कारादि तन्त्रमपि तत्र निहितं वर्तते। यस्य अन्तर्मनसा वयम् अनुष्ठानं कुर्मः चेत् तस्यापि आन्तरिकपरिणामः भवति। अतः तत्र बहिरङ्गसाधनम् अन्तरङ्गसाधनमिति अष्टाङ्गयोगविषये योगनिरूपणं यत् कृतं वर्तते महर्षिणा, तस्यापि प्रयोगपक्षः आध्यात्मिकपक्षः उभयपक्षः वर्तते। अतः तस्य सम्यक् आलोचनं, प्रचारप्रसारः, बहुलतया तस्य उपयोगः कथं समाजे स्यात् तद्विषये अस्माभिः चिन्तनीयम्। यतोहि वयं संस्कृतस्य दायादाः स्मः, संस्कृतस्य वंशे समुत्पन्नाः, संस्कृतकुलोद्भवाः। तदानीम् अस्माकम् इदं कर्तव्यं भवति यत् अस्माकं मनीषिभिः महर्षिभिः यत् उपायनरूपेण दत्तं तस्य सम्यक् संरक्षणं संवर्धनं करणीयं। तदानीमेव संरक्षणं संवर्धनं भविष्यति यदा वयम् अस्य तत्त्वस्य अधिकाधिक जनजनेषु, ग्रामेषु, नगरेषु प्रचारप्रसारं कुर्मः, तदानीमेव अस्य कर्तव्यस्य सम्यक् परिपालनं भवितुम् अर्हति। योग तत्र मानव योगस्य लक्ष्यं वर्तते पूर्णमानवनिर्माणं। यत् शिक्षायाः उद्देश्यं वर्तते मनुर्भव इति शिक्षायाः एकम् उद्देश्यं वर्तते। मनुर्भव नाम उत्तममानव भव। तर्हि उत्तममानव कदा भवति? यदा जनः संयमितः भवति। संयमः कदा प्राप्नोति? यदा योगानुष्ठानं करोति। अतः अनया दृष्ट्यापि यथा विज्ञानेन सर्वं नियन्त्रणम् अद्यतन जगत् वर्तते, तथैव मानवरूपयानस्य अथवा शरीरस्य रथस्य नियन्त्रणं
योगविज्ञानेन भवितुम् अर्हति। योगविज्ञानम् अत्र रिमोट् रूपेण कार्यं करोति, नियन्त्रकरूपेण कार्यं करोति। अतः अस्य योगविज्ञानस्य सैद्धान्तिकपक्षे तु संस्कृतज्ञाः पठन्ति जानन्ति, प्रयोगपक्षस्य अधिकतया प्रचारः अस्माकं प्रान्ते यत्र वयं तिष्ठामः ग्रामे जनेषु कथं प्रसारणीयं तदर्थमपि अस्माकम् इदमेकं कर्तव्यं वर्तते। धर्मः नाम अदृश्यपदार्थः वर्तते, अदृष्टपदार्थः वर्तते, परन्तु यद्वयं लोके कुर्मः प्रत्यक्षं यस्य परिणामः मिलति स एव धर्मः, तत् कर्तव्यपदेन व्यपदिश्यते। अतः धर्मस्य अपरं नाम कर्तव्यमेव, कर्तव्यं तु प्रत्यक्षीकृतं वर्तते। अतः यावत्पर्यन्तं वयं स्वकर्तव्यं सम्यक् आचरामः तदानीमेव योगविज्ञानं सफलं भवति, इतोपि समाजकल्याणाय उपकरोति इति मम विचारः। अपि च तत्र योगविषये यदा गुणात्मक अनुसन्धानचिन्तनं यदा वयं चिन्तयामः, यतोहि विद्यायाः पक्षत्रयं वर्तते, स्वाध्यायः, शिक्षणम्, अनुसन्धानम्। एतत् पक्षत्रयं स्वीकृत्य एव विद्यायाः समृद्धिः भवति। एतस्य पक्षत्रयस्य समरूपेण वयं यदि तस्य ज्ञानं सम्यक् प्राप्य प्रयोगे आनयामः तदानीमेव तस्याः विद्यायाः प्रसिद्धिः लोके भविष्यति। अनेन योगविज्ञानेन इच्छाशक्तेः, क्रियाशक्तेः, ज्ञानशक्तेश्च संवर्धनं भवति। यदा इच्छाशक्तिः अस्ति, ज्ञानशक्तिरस्ति, क्रियाशक्तिः अस्ति, तदानीम् अवश्यम् अस्माकं जीवनं सफलं भवति, असम्भवं सम्भवं भवति। यत् कर्तव्यं, यत् लक्ष्यमस्ति तद् अवश्यम् अनायासेन वयं प्राप्तुं शक्नुमः। एतत् सर्वं सम्भवति केन? योगविज्ञानेन। अतः आचरणपक्षं स्वीकृत्य मया अत्र विज्ञानपदं प्रयुक्तं, प्रायोगिकपक्षं स्वीकृत्य एव अत्र विज्ञानपदं प्रयुक्तम्। अतः अत्र चिकित्साविज्ञानं भवितुमर्हति, शरीरविज्ञानं भवितुमर्हति, अभ्यासविज्ञानं भवितुमर्हति, दर्शनमपि विज्ञानमेव अस्ति। अतः योगविज्ञानमिति मया एवं चिन्तितम्। एतावत् अहम् उक्त्वा भवतः सर्वान् निरामय जीवनम् ईश्वर प्रददातु इति भगवन्तं देवादिदेवं सोमनाथं सम्प्रार्थ्य अत्रैव विरमामि। यदि कोऽपि प्रश्नः अस्ति प्रष्टुम् अर्हन्ति। धन्यवादः। प्रश्नाः सन्ति वा? आं पृच्छन्तु। भोलेश्वर पृच्छतु, चिन्ता नास्ति। नमो नमः महोदय, मम नाम विप्रवरः। नमो नमः विप्र, वदतु। मम एकः प्रश्नः अस्ति। हा। तथा उक्तं यत् योगदर्शनम् आधुनिकं विज्ञानं भवति। भवति अनयोः भेदः कः? योगदर्शनम् आधुनिकविज्ञानं। विज्ञानमिति शब्देन शब्दस्य अर्थः कः? आधुनिकविज्ञानशब्दस्य अर्थः कः? तत् रसायनविज्ञानं भवतु, पदार्थविज्ञानं भवतु, तस्य प्रत्येकस्यापि विज्ञानस्य स्वरूपभेदः तु अस्ति एव आधुनिकविज्ञाने अपि। यतः योगस्य विज्ञानपदम् एतदर्थं भिन्नम् आधुनिकविज्ञानतः। योगदर्शनं विविधरोगाणां निदानं वर्तते। अतः चिकित्साविज्ञानकारणेन योगविज्ञानमपि आधुनिकविज्ञानतः भिद्यते। धन्यवादः। इतोपि केषां मनसु यदि संशयाः सन्ति पृच्छन्तु। हरि ओं महोदय। पृच्छतु। मम नाम विवेकः। महोदय, योगासनं मध्ये
योगासन प्राणायाम मध्ये भेदः किमस्ति? योगासन प्राणायामे वेद तु तत्र ग्रन्थे दत्तमेव वर्तते। योगासन आसनं नाम यत् सुखेन अनुष्ठातुं शक्यते तद् आसनं वर्तते। तस्यापि आसनस्य विविधभेदाः सन्ति। एकैकस्य आसनस्य उदाहरणार्थं वज्रासनं वर्तते। वज्रासनस्य परिणामः किम् अस्ति? भुक्तस्य जीर्णीकरणं, अनन्तरं तत्र उरु प्रदेशस्य मांसखण्डानां दृढीकरणम्, एते सर्वे लाभाः वर्तन्ते। आम् महोदय। प्राणायामस्य तु प्राणशुद्धिः वर्तते। ऑक्सीजन वर्धनं, शरीरे अम्लजानस्य वृद्धिकारकं वर्तते प्राणायाम। अतः भेदः तु अस्ति, कार्यभेदेन, स्वरूपभेदेन, क्रियाभेदेन, अनुष्ठानभेदेन वर्तते एव परिणामः भेदः। आम् अमरज्योति किमपि प्रष्टुमिच्छति? महोदय पृच्छतु। योग माध्यमेन कथम वयं कथं मानसिक शुद्धिं कुर्मः? तत्र मानसिकशुद्धि, तत्र अन्तरङ्गसाधनानि अष्टाङ्गयोगेषु उक्तानि खलु। अष्टाङ्गयोगेषु अन्तरङ्गसाधनानि यानि त्रीणि उक्तानि, तैः त्रिभिः साधनैः मनसः शुद्धिं कर्तुं शक्यते। अपि च अनुलोम विलोमादिद्वारा अपि प्राणशुद्धिः भवति चेत् मनःशुद्धिः अपि भवति परोक्षेण। अन्तरङ्गसाधनमेव तत्र मुख्यं कारणं वर्तते। अन्येषां प्रश्नः अस्ति वा? अस्तु, तर्हि समापयन्तु। प्रायतः समाप्तः। अग्रे सारय। महोदय, मम एकः प्रश्नः अस्ति। करोतु करोतु। महोदय, चत्वारि योग एवं अष्टयोग एतेषां मध्ये भेदः कः? न किं, कः प्रश्नः? चत्वारि योग नाम ज्ञानयोग, भक्तियोग इत्यादि एवं तत्तु अष्टाङ्गयोग तु योगसाधनानि। अत्र तु योगप्रकाराः, योगप्रकारः कस्य योगस्य कस्मिन् प्रभावः इति मया उक्तम्। अष्टाङ्गयोगसाधनानि भवन्ति। अतः तयोः भेदस्तु वर्तते। मया तत्र प्रसङ्गे उक्तमेव भाषणे। भवत्याः प्रश्नस्य उत्तरं तत्र आगतमेव अस्ति। हरि ओम् महोदय। महोदय, चिन्तनस्य निराकरणार्थं कस्य आसनं सम्यक् अस्ति? चिन्तनस्य निराकरणं नाम कीदृशस्य चिन्तनस्य? मस्तके यत् टेन्शन् अस्ति तद्। तर्हि शवासनं कुर्वन्ति चेदपि गच्छति। तदानीं तत्र लये समाधयेत् चित्तं, विक्षिप्तं शमयेत् पुनः, सकसायं विजानीयात्, समप्राप्तं न चालयेत् इति अस्य अमुं मन्त्रं पठित्वा यदा वयं योगनिद्रायां तिष्ठामः तदानीं सर्वापि दुश्चिन्ता दूरं गच्छति। आम्। मंत्र तत्र उपनिषत् मंत्र एव अस्ति अयं। लये समाधयेत् चित्तं, विक्षिप्तं शमयेत् पुनः, सकसायं विजानीयात्, समप्राप्तं न चालयेत्। अस्तु, धन्यवादः महोदय। स्वागतं स्वागतं। अग्रे सारयामः। सम्प्रति अस्माभिः सह अस्ति मान्य आयुष्मन्त षडङ्गी महोदय, संस्कृतभारत्याः उत्कलप्रान्तस्य प्रान्त अध्यक्ष महोदयः। महोदयं निवेदयामि स्वकीयं
आशीर्वचोभिः अस्मान् प्रचोदयन्तु इति महोदय। हरि ओम्। श्रूयते महोदय? अस्माकं प्रान्तपक्षतः प्रचार विभाग पक्षतः आयोजिते अस्मिन् विश्वयोग दिवस पालनावसरे सर्वेषां कृते हार्दं स्वागतम् अभिनन्दनं च। कार्यक्रमे मुख्यातिथिरूपेण विराजमानानां अस्माकं प्रिय विधायक महोदयानां समीपे पुनश्च अस्माकम् अत्यन्तं प्रियाः सोमनाथ विश्वविद्यालयस्य कुलपतिपादानां सेनापति महोदयानां समीपे पुनश्च आयोजितानां कार्यकर्तॄणां समीपे अहं कृतज्ञतां ज्ञापयामि। वास्तविकं महोदय यत् अस्माकं समीपे उपस्थापनं कृतवान् महोदयः सेनापति महोदयः योगतत्त्वं योगविज्ञानं पुनः विश्वयोगदिवसः यत् एक पर्व नास्ति उत्सव नास्ति अस्माकम् एक जीवनयात्रा इति यत् महोदय उक्तवान् तस्मिन् विषये अस्माकम् अवधानं भवेत्। अत्यन्तं प्रियः अहं माने अत्यन्तम् आनन्दम् अनुभवामि। अस्माकं कार्यकर्तारः अपि तेषां प्रतिस्पन्दं प्रकटनं कृतवन्तः। विभिन्न तेन माध्यमेन प्रश्नाः अपि उपस्थापिताः, समाधानमपि जातं महोदयस्य माध्यमेन। तर्हि एतत् चिन्तनीयमस्ति यत् योगः यथा सुखेन आनन्देन जीवनयापनस्य यथा एक माध्यमं भवति, साधनं भवति, देहत्यागस्य अपि एक माध्यमम् एतस्मिन् अपि विषये अपि अस्माकं ध्यानं भवेत्। यतः अधुना एक समस्या यत् राइट टू फंडामेंटल राइट यथा वर्तते, विभिन्न अधिकाराः यथा सन्ति, अधुना अस्माकं समीपे आवश्यकता अभवत् नै राइट टू डेथ। तर्हि अस्माकं मम वक्तव्यस्य आशयः अस्माकं शास्त्रेषु माने इच्छा मृत्यु निमित्तम् अधिकारस्य आवश्यकता नास्ति, योगमाध्यमेन शरीरं त्यागं कर्तुं शक्यते आनन्देन इति अपि योगशास्त्रे वर्तते। तदर्थमेव तु वयं सर्वे जानीमः रघुवंश महाकाव्ये कवि कालिदासः वर्णयति रघुवंश राजन्यानां गुणावली वर्णना प्रसंगे किं योगेनान्ते तनुत्यजाम्। तर्हि आनन्दपूर्वकं स्वस्थ जीवनयापनस्य यथा मार्गः देहत्यागस्य अपि एक सुन्दर मार्गः भव्य मार्गः योगः। वास्तविकं योग एक विज्ञानं वर्तते। प्रत्येकस्य जीवने प्रतिदिनं एतेषां यदि व्यवहारः भविष्यति नूनं सम्यक् एक परिणामः अस्माकं निकटे आगमिष्यति, अत्र संशयः नास्ति। महोदयाः कुलपति महोदयाः पुनः अतिथिवराः विधायक महोदयाः एते सर्वे अस्माकं यत् अद्य उत्साहवर्धनं कृतवन्तः वयं वास्तविकम् एतेषां निकटे कृतज्ञाः एव। भूयो भूयो नमस्कारान् विज्ञाप्य अहं विरमामि विस्तरात्। नमस्कारः। धन्यवाद महोदय। सम्प्रति धन्यवाद अर्पणं कर्तुं भाग्यलक्ष्मी पाढी भगिनीं निवेदयामि। महोदय। नमो नमः। सायम् अद्य अस्मिन् कार्यक्रमे योगविज्ञानम् इति विशिष्टव्याख्यानमालायां ये मुख्यातिथिरूपेण समागतवन्तः श्री मनोरञ्जन ध्यान सामन्तराम महोदयानां कृते मत्पक्षतः तथा च अस्माकं संस्कृतभारती उत्कलपक्षतः सहृदयात् कृतज्ञता तथा धन्यवादम् अर्पयामि। योगविज्ञानम् इति विषयम् आधारीकृत्य ये अस्माकं मार्गदर्शनं कृतवन्तः अस्य कार्यक्रमस्य मुख्यवक्ता श्री प्रोफेसर सुकान्त कुमार सेनापति महोदयानां कृते अपि प्रणतिपुरस्सरं धन्यवादम् अर्पयामि। तथा अस्माकं संस्कृतभारती उत्कलस्य अध्यक्ष महोदयः श्री आयुष्मत् षडङ्गी महोदयस्य कृते अपि धन्यवादं व्याहरामि। अन्तिमे
ये सभासञ्जानं कृतवन्तः तथा सर्वे ज्येष्ठाः गुरवः ये अत्र उपस्थिताः तेषां सर्वेषां कृते अपि मत्पक्षतः तथा संस्कृतभारती उत्कलपक्षतः धन्यवादं वितरामि। धन्यवादः। धन्यवादः भगिनी। सर्वेषां कृते धन्यवादः। सम्प्रति सभापति महोदयानाम् अनुमत्या शान्तिमन्त्रेण अस्य कार्यक्रमस्य समापनं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। नमो नमः। नमो नमः सर्वे। नमो नमः। नमो नमः। शुभरात्रि, पुनर्मिलामः। नमो नमः, शुभरात्रि, नमो नमः। पुनर्मिलामः। नमो नमः। जय श्री राम।